मित्राणि तत्र समुपस्थिताः अस्माकं डीन् महोदय अन्ये अपि प्रोफेसर उपेन्द्रनाथ त्रिपाठी महोदयेन बहु समीचीनतया तत्र पर्यावरणविषयम् अधिकृत्य सकलान् विषयान् तत्र संगृह्य उपन्यस्तवन्तः। परन्तु अहं किञ्चित् वदामि, एष पर्यावरणविषये धर्मदेशस्य विद्वान् विषये तेन उक्तं एतत् न भवति। अरे लगाओ लगाओ। शर्मणदेशस्य जे विद्वांसः उक्तवन्तः, मया तु दृष्टं जे पाश्चात्य राष्ट्रेषु शैत्यं भवति, शीततायाः आधिक्यं तत्र अनुभूयते। अतः तेषां नदी पर्वतादिषु निर्झराः प्रवहति, नद्यः सन्ति, तेषां किञ्चित् प्रयोजनं नास्ति। अतः ते किं कुर्वन्ति, जत्र तत्र यन्त्राणि सन्ति, बहु बृहदाकारकानां यत् वर्तते तत्र तेषां मलानि, यन्त्रागारस्य मलानि ते नद्यामेव प्लावयन्ति। अतः सर्वमेव दूषितानि कुर्वन्ति। अपि च ते गत्वा समग्रे धरणीतले यत्र कुत्रचित् सुवर्णादिकं हिरण्य तत्र लोहादिकं लभ्यते, सर्वं खनयित्वा आनीय विक्रयं कुर्वन्ति, अथवा तेषां यद् वर्तते यन्त्रालयः तत्र निर्माणं कुर्वन्ति। अतः पाश्चात्य राष्ट्रे तेषां विकासाय समग्रं विश्वं ध्वंसीकृत्य इदानीं किं वदन्ति, इदानीं पेरिस कन्वेन्शन तदनन्तरं क्योटो कन्वेन्शन इत्यादिकं सर्वासु सभासु ते वदन्ति यत् एशिय राष्ट्रेषु पर्यावरणस्य नाशो भवति। अरे भवन्तः एव नाशस्य कारणानि सन्ति। अत्र वदन्ति किं पर्यावरणस्य नाश सञ्जातः। अतः तेषां पर्यावरणस्य अथवा इकोलॉजी, तथा पाश्चात्य राष्ट्रे इदानीं योगा चलति, योगा, तेषां योगा अस्माकं योगः इत्यनयोः भेदः अस्ति। ते किं कुर्वन्ति, योगा कुर्वन्ति, अधिकं मद्यमांसादिकं भक्षितुं शरीरं समर्थयन्ति, यथा तन्निमित्तं ते योगासनादिकं व्यवहरन्ति। ते किं कुर्वन्ति, गृहे हस्ती अस्ति, अतः बलिवर्धस्य स्थाने हस्तिं निवेशयतु हल निमित्तं। तद्वत् हाथी को हल में जुताना, तद्वत् किं कुर्वन्ति, पर्यावरणस्यापि इकोलॉजितः भेदः अस्ति। कः भेदः, तदेव वच्मि। पश्यन्तु, अस्माकं सर्वत्र सर्वेषु कर्मकाण्डेषु अपि धर्मार्थ कर्म मोक्ष निमित्तं, पुनः यज्ञार्थं, यज्ञं वै श्रेष्ठतमं कर्म इत्यादिकं तेन उक्तं। सकल ये खलु मंत्राः हरिण व्यवहृताः, सर्वे मंत्राः खलु उपयुक्ततया महोदयेन व्यवहृतं। तत्र किं भवति, भौतिक विषयाणां द्रव्याणां अवधानता तेषाम् अस्ति, केवलं स्वरक्षार्थं। परन्तु पृथिव्याः रक्षार्थं भवन्तः जानन्ति, श्रीमद्भागवते कथं पृथिवी माता गौरूपेण गच्छति ब्रह्मणः समीपं देवान् पुरस्कृत्य। अतः तथा अस्मद्देशे किं भवति, पर्यावरणस्य तु भवति किं, मानसिकी परिवर्तनम्। अस्माकं धर्म अर्थ काम मुख्याणां तत्र संयोजनं भवति पर्यावरण रक्षणे। तेषां किं भवति, तेषां केवलं स्वस्य रक्षणार्थम्। अत्र समूह पृथिव्या किं भवति, अस्माकं प्रार्थना भवति, काले वर्षतु पर्जन्यः पृथिवी सस्यशालिनी गो ब्राह्मणेभ्यः सुखमस्तु नित्यं लोकाः समस्ताः।
गो ब्राह्मण सर्वेषाम् अतः तत्र माता भूमि पुत्रो हम पृथिव्यां जहाँ आत्मा जहाँ खलु स्वयं पृथिव्याः जंत्रणाम् अनुभूयते अनुभवति स किं करोति स पर्यावरणस्य रक्षणं करिष्यति। अतः अस्माकं देशे पर्यावरण निमित्तं सर्वे उपायाः सन्ति परन्तु हा हतविधि वैदेशिकाः यदा शासकाः अभूत् सर्वान् एव उत्खाट्य जेतु अस्माकं शासकाः अभवन् आङ्ग्लेयाः प्रभृतयः सर्वान् एव तेषां वृक्षादयः छित्त्वा खनिजादिकं द्रव्यं सर्वं नीत्वा लण्डन् नगर्यां माञ्चेस्टर् मध्ये ते स्थापितवन्तः। लण्डन् नगरी निर्माणं जातं तदर्थम्। अतः तेषाम् अस्माकं देशे अपि किं भवति जनसंख्या वर्धनं भवति सर्वेषां तु योगक्षेमार्थं निर्विवादतया वयं प्रकृतेः ध्वंसं साधयामः। तदर्थम् इदानीं सर्वेषां खलु दायित्वम् अस्ति यथा महोदयेन उक्तं दशपुत्र समावापि दशपुत्र समो वृक्षः इत्यादिकम् अस्ति। तदनिमित्तम् अस्माकं वृक्षस्य पुनः कुत्रचित् वल्मीकस्यापि पूजा भवति वल्मीकमपि ध्वंसं मा करोतु यद्यपि अस्माकं गृहे बहु उत्पादनं संसाधयन्ति ते तेषामपि ध्वंसं न करोतु तस्यापि पूजा भवति न। अतः दट् इज एटिट्यूड अस्माकं मनोवृत्ति भवति पर्यावरणस्य वैदिक पर्यावरणस्य मनोवृत्ति भिन्ना अस्ति पाश्चात्य पर्यावरणस्य मनोवृत्ति भिन्ना अस्ति। अतः भवन्तः अभिनन्दनीयाः बहु समीचीनतया भवन्तः उक्तवन्तः। मम यत् किमपि वक्तव्यम् आसीत् इदानीं न केचन श्रोतुम् इच्छन्ति न वा न कोऽपि वर्तते अत्र केवलं विद्वांसः सन्ति ते सकल ज्ञानवेदिनः सन्ति तेभ्यः अहं किम् अधिकं वा वच्मि। मम वेदे शरीरविज्ञानं तावत् चिन्तितं कदाचित् अहं प्रत्यहं मम शाखायाः अध्ययनसमये मम मनसि एका चिन्ता आगच्छति पश्यन्तु इदानीं पाश्चात्यराष्ट्रे जे एनाटॉमी एंड फिजियोलॉजी जे कुर्वन्ति शरीरछेदनं कृत्वा एनाटॉमी मीन्स छेदनं अना छेदनं कृत्वा कश्चित् डाक्टरः तदा एनाटॉमी पुस्तकं लिखितवान् रात्रौ गत्वा श्मशानतः तेषां तु पृथितानि भवन्ति न मृतशरीराणि अतः तान् सर्वम् उद्घाट्य कर्तयित्वा सकलं दृष्ट्वा एव पुस्तकानि लिखितवान् तदर्थं स दण्डितः सञ्जातः। परन्तु अस्माकं तत्र जे खलु ऋषयः तत्र ऋग्वेदेपि तदा जखमा रोगस्य निराकरण समये सूक्त संख्या भवति 161तः दशममण्डलस्य 163 पर्यन्तं तत्र जखमा रोगस्य निराकरणोपायाः सन्ति प्रार्थना अपि वर्तते। एतत् खलु भवति सूक्ष्मचिकित्सा अपि आवश्यकी अस्ति। यथा कश्चित् उन्मत्तः भवति चेत् तस्य निराकरणस्य उपायः किं भविष्यति ऑटो सजेशन साइकोलॉजिकल ट्रीटमेंट मनस्तात्विक चिकित्सा तन्मे मनः शिव संकल्पमस्तु। तथैव अत्र अक्षि नासिका कर्णौ शीर्ष मस्तक मस्तिष्क जिह्वा ग्रीवा अंत गुद हृदय उरु स्टिबन पार्श्वे श्रोणी लोम पर्व पखम प्रभृतय अवयवानां विश्लेषणं ऋग्वेदे वर्तते सहस्रशीर्षा पुरुषेऽपि अस्ति। अपि च चरक संहितायाम् अनन्तरं तद्विषये लिखितम् अस्ति। अतः ऋग्वेदस्य एतस्य मन्त्रस्य महत्त्वं तदर्थम् अस्ति। भवन्तः एतत् सर्वं मम पत्रस्य परिप्रकाशन समये ज्ञास्यन्ति। इदानीं अन्यदेकः महत्त्वपूर्ण विषयः अस्ति सौत्रामणि जाग प्रसङ्गः। सौत्रामणि जाग प्रसङ्गे सरस्वती अश्विनौ
इन्द्रस्य शरीर निर्माणं कृतवन्तः तत्र अस्माकं संसारे किमर्थं वृक्षाणाम् आवश्यकता अस्ति, किमर्थं पर्यावरणस्य आवश्यकता अस्ति, यतोहि तेषां सम्बन्धिता ये खलु वृक्षाः सन्ति, पशवः सन्ति, तेषां सम्बन्धिताः सन्ति अस्माकं शरीरस्य प्रत्येकस्य अङ्गप्रत्यङ्गस्य सम्बन्धः अस्ति। सम्बन्धिताः सन्ति सर्वे, अस्माकम् अङ्गानि सम्बन्धितानि सन्ति। तस्य निर्माणं केन केन द्रव्येण निर्मितम्। एतत् सर्वमेव यजुर्वेदस्य 19तमे अध्याये राजसनीय संहितायां तथैव तत्र एकाणो संहितायां अपि च तैत्तिरीय संहितायाम् अपि भवन्तः जानन्ति तस्मिन्नेव प्रसंगे कथं शरीर निर्माणस्य विज्ञानं निहितमस्ति। अतः इदानीं तस्य का आवश्यकता? अरे एतत् इदानीं तु विज्ञानस्य अभिवर्धनं जातम्, इदानीं का आवश्यकता? इदानीं भवति आवश्यकता केवलम् इदानीन्तन जे वैज्ञानिकाः इदानीम् एका प्राणी विज्ञानस्य आचार्य तस्य शिष्यै तस्याः शिष्यै साकं किञ्चित् हार्मोन् प्रदानं कृत्वा सा किं कृतवती, मण्डूकस्य हार्मोन् प्रदानेन एकस्य पादस्य उद्भवः सञ्जातः, अधिकपादस्य उद्भवः। नेचर पत्रिकायां तत् प्रकाशितमस्ति। भवन्तः जानन्ति नेचर इज वेरी वेरी ए हाईली सोफिस्टिकेटेड जर्नल जत्र एकस्य भारतवर्षे 15 जनानाम् अपि तत्र पत्राणां प्रकाशनं स्यात्। नेचर पत्रिकायाः अपि बहु मार्गं भवति। 100 पृष्ठात्मक पत्रिकायाः मूल्यं 5 लाख रूप्यकाणि भवति। तत्र 1 पृष्ठात्मकं प्रकाशितं भवति, तत्र तेन प्रकाशितं। तर्हि तस्तेन मया तु पृष्टं भवताम् अनेन किं लप्स्यते? न अद्य कस्यचित् पादच्छेदं पदस्य कर्तनं जातम् एक्सीडेंट द्वारा, पदकर्तनं जातम्, कस्यचित् अंगस्य कर्तनं जातम्, तर्हि तत्र भविष्यति शोधकार्यद्वारा किमपि हार्मोन् दत्त्वा तस्य अंगस्य पुनः निर्माणं करिष्यते वा इत्येव जिज्ञासा। तदर्थम् एषा संशोधनकार्यं चलति। एतत् संशोधनकार्यं तथैव अस्माकं वेदे यद् वर्तते तेषां ज्ञानं खलु वैज्ञानिकानां नास्ति। अतः ते यदि तस्य उपयोगं करिष्यन्ति, कदाचित् एकम् उदाहरणं प्रयच्छामि। अस्माकं पश्यन्तु यत्र मूर्ति निर्माणं भवति, मूर्ति निर्माण समये यद् भवति अतीव कठिन प्रस्तराणि तेन मूर्ति निर्माणं क्रियते। अतः कठिन प्रस्तरेषु लघु वस्त्रस्य किमपि लता प्रभृतिकं निर्मितं भवन्तः कोणार्क मन्दिरे अपि द्रष्टुं शक्नुवन्ति, कुत्रचित् अपि द्रष्टुं पतन्ति। तर्हि तस्य पुनः कथं भवति? लोहेन न संभवति, भग्नं भविष्यति। हिरकादि द्वारा भी न संभवति। कथं भवति? अस्माकं देशे तस्य निर्माण निमित्तं कला आसीत्, येन किं भवति, फलानां रस प्रयोगेण तत्तु कोमलं भवति। पुनः ते किमपि खोदनं कृत्वा पुनः अपर कस्यचित् फलस्य रसेन पुनः पूर्वावस्थां प्राप्नुवन्ति। एतत् खलु सर्वं कौटिल्ये अर्थशास्त्रे अस्ति। अतः एतस्य प्रयोगः अपि अस्माकं वैज्ञानिकाः न जानन्ति। अस्माकं देशे यद् ज्ञानम् अस्ति ते तु लैबोरेटरी मध्ये किमपि परीक्षां कृत्वा न लिखन्ति। अतः विज्ञानस्य धारा भिन्ना अस्ति। यद् विषये ते चर्चितवन्तः चर्चन्तु नाम, परन्तु वैज्ञानिक अन्वेषणं ते तेषां परिभाषा वर्तते। लैबोरेटरी मध्ये परीक्षा भवति। अस्माकं किं भवति, आर्ष परंपरा द्वारा तद् ज्ञानम् आगच्छति।
अतः आर्ष परंपरा प्राप्त ज्ञान से उपयोगम यदि सम्यक्तया वयं कर्तुं प्रभवामः वैज्ञानिकाः करिष्यन्ति तर्हि तेषाम् उपकाराय भविष्यति, संसारस्य उपकाराय भविष्यति इति सम्। सर्वेभ्यः धन्यवादाः। स्वल्पमप्यस्य धर्मस्य त्रायते बहुत महतो मया इति न्यायेन ये खलु स्वल्पसंख्यकाः सन्ति विद्वांसः तेभ्यः सर्वेभ्यः हार्दं कार्तज्ञं विरमामि।